नमो नमः। शिक्षा शास्त्री कक्षायां मुहुर्मुहुः स्वागतं व्याहरामि भवताम् अत्र सर्वेषां शिक्षा शास्त्रीय छात्र छात्राणां कृते। मैदानन्दस्य विषय वर्तते संस्कार भारती शिक्षक प्रशिक्षण महाविद्यालय। भवताम् सर्वेषां पुनः स्वागतं व्याहरामि। कथमस्ति सौभाग्यम भवताम् अत्र शिक्षणस्य कृते? यतो हि सर्वेषां शिक्षाशास्त्रीय छात्र छात्राणां कृते अस्माकं महाविद्यालये परिसरे पठन पाठनस्य व्यवस्था सम्यक्तया प्रचलति, यथा ऑनलाइन माध्यमेन कक्षायां अंतर्जाल माध्यमेन नाना विधे प्रयासं कुर्वन्ति सर्वे मिलित्वा, येन भवतां कृते शिक्षणं सम्यक्तया भवेत् इति। अतः अस्माकं कृते भवतां कृते सर्वेषां कृते महदानन्दस्य विषय अस्ति। सर्वप्रथमं अहम् संस्कृत शिक्षण अधिकृत्य भवतां समक्षे प्रस्तुतम् अभवत्। कथम संस्कृत शिक्षण, तत्र के विषया पठनीया वर्तते भवतां कृते? अतः परिचयात्मक कक्षायां संप्रति संस्कृत शिक्षणस्य परिचयात्मक कक्षा प्रचलति, तत्र संस्कृत शिक्षणे किं किं बिन्दवः पठनीयाः सन्ति, तेषु प्रथमं किं पठनीयं, कथम् आवश्यकं वर्तते अस्माकं कृते संस्कृत शिक्षणम् इति। यथा संस्कृत शिक्षणं भवतां कृते आवश्यकम् अस्ति, यतो हि भवद्भिः कृते पाठ्यक्रमस्य नाम अपि शिक्षाशास्त्री अस्ति। शास्त्री अर्थात् परम्परागत विषयाधिकृत्य ये पठन्ति ते जनाः शास्त्री भवति। तत्रापि संस्कृते किं कथं पाठनीयं वर्तते इति अधिकृत्य पाठनं भवेत् शिक्षणम् इति संस्कृतशिक्षणम्। संस्कृते किं पठनीयं वर्तते, संस्कृते शिक्षणं कथं कार्यते इति विषये के विश्वविद्यालयेन तत्र पाठ्यक्रमस्य निर्धारणं कृतं, किं कृतं, कथं कृतं, के विषयाः तत्र अधिकृत्य भवतां कृते पाठनीयम् अस्ति इति। यतो हि पाठ्यक्रमस्य निर्माणस्य सिद्धान्तः भवतां कृते पाठ्यक्रमे अस्ति, परञ्च यदा कमपि विषयम् अधिकृत्य यदि पाठनीयं वर्तते तदा पाठनस्य कृते अध्यापकानां कृते छात्राणां कृते तत्र उद्देश्यानि भवन्ति। कमपि कार्यं यदि क्रियते चेत् तर्हि तस्य कार्यस्य उद्देश्य अपि भवेत्। यतो हि उक्तम् अस्ति विना उद्देश्येन मन्दोऽपि न प्रचलति हि, अर्थात् कमपि उद्देश्यम् अधिकृत्य यदि भवतां समक्षे पाठनीयं चेत् पठनं चेत् कथं भवेत्, यथा भवेत् तथा तस्य लक्ष्यमपि नास्ति, तस्य पूर्तिमपि नास्ति, तस्य कृते आवश्यकम् अस्ति पूर्वम् अस्माकं कृते पाठ्यक्रमस्य निर्धारणं भवेत् तत् कथं पठनीयं चेत्,
पाठ्यक्रमम् अधिकृत्य कथं पठनीयं चेत् क्रमशः पठनीयं चेत् तत्र संस्कृतशिक्षणे विश्वविद्यालयेन पञ्च अनिविधि इति अधिकृत्य भवतां पाठ्यक्रमे सम्मिलिताः सन्ति। तेषु अध्यापकः केन विधिना तत्र पाठ्यते, छात्रा कं स्वीकृत्य तत्र पठति इति उद्देश्याः सन्ति, सम्मिलिताः सन्ति। पाठ्यक्रमस्य सिद्धा उद्देश्यः पूर्वमेव लिखिता उल्लिखिता अस्ति पाठ्यक्रम मध्ये सिलेबस् मध्ये। तत्र प्रथमानिविधि अस्ति संस्कृतभाषायाः प्रकृति का, संस्कृतभाषायाः प्रकृति कथम् अस्ति इति विषये तत्र पठिष्यामः अग्रिमकक्षायां। तदनन्तरे अस्ति संस्कृतभाषायाः महत्त्वं किम् अस्ति, संस्कृतभाषायाः ऐतिहासिकमहत्त्वं, संस्कृतभाषायाः आध्यात्मिकमहत्त्वं, संस्कृतभाषायाः सांस्कृतिकमहत्त्वं कथम् अस्ति अस्माकं जीवने, अस्माकं कृते, छात्राणां कृते, सर्वेषां कृते वा। आध्यात्मिकमहत्त्वं किम् अस्ति, कथं संस्कृत अस्माकं जीवने आध्यात्मिकमहत्त्वम् आधत्ते, कथं वैज्ञानिकमहत्त्वम् अस्माकं जीवने अस्ति संस्कृतशिक्षणस्य, एते विषयाः अधिकृत्य प्रथमनिविधि विषयाः सन्ति। संस्कृतभाषायाः पाठ्यक्रमे स्थानं कथम् अस्ति, संस्कृतभाषायाः स्थानं पाठ्यक्रमे कथम् अस्ति, संस्कृतभाषायाः पाठनस्य उद्देश्यानि कथम् अस्ति प्राथमिकस्तरे, माध्यमिकस्तरे, उच्चमाध्यमिकस्तरे वा उच्च शिक्षासु संस्कृतशिक्षणस्य उद्देश्यानि कानि कानि, अर्थात् संस्कृत पाठनीयं चेत् कथं पाठनीयं, किमर्थं पाठनीयम् इति तस्य उद्देश्यानि निर्धारितानि सन्ति। तेषाम् अवलोकनं पाठनं कक्षायाम् अग्रे अनन्तरकक्षायां भविष्यति इति। तत्र संस्कृत अध्यापकाः अध्यापकाः भवन्ति, परञ्च तत्र संस्कृत अध्यापकाः कीदृशाः भवन्ति, संस्कृत अध्यापकानां गुणं कथम् अस्ति, कानि दोषानि सन्ति तत्र अवृतानि सन्ति, तेषु अपमार्जनं कथं भवेत् इति वयं पठामः अग्रिमकक्षायाम्। ईदृक् भवति प्रथमानिविधि, द्वितीयानिविधि भवतां कृते तत्र निर्धारिता सन्ति भाषाणां कौशलानि, अर्थात् किमपि भाषा यदि पाठ्यते चेत् तर्हि तस्या भाषाया कौशलानि तत्र भवन्ति, नानाविधि भाषाः सन्ति, तत्र तेषां भाषाणां पाठनाय विविधानि कौशलानि सन्ति। तत्र चत्वारि कौशलानि सन्ति, श्रवणं, पठनं, वाचनं, लेखनम् इति। तेषां मातृभाषा भवेत् चेत्, आङ्ग्लभाषा भवेत् चेत् वा अन्यान्य कोऽपि भाषा भवति चेत् तदा तेषां कौशलानां चतुर्षु कौशलेषु विकासः भवति चेत् तर्हि शिक्षणस्य कृते, शिक्षकस्य कृते, छात्राणां कृते तत्र भाषायां दक्षता भवति इति। तत्र शिक्षणे शिक्षाशास्त्रीय छात्राणां कृते प्रथमं कार्यं भवति शिक्षणम् इति। तत्र शिक्षणं कथं कार्यते, शिक्षणस्य केचन सूत्राणि भवन्ति, तेषु प्रथमं ज्ञातात् अज्ञातं प्रति, स्थूलात् सूक्ष्मं प्रति, अनेकानि शिक्षणसूत्राणि भवन्ति, तेषाम् अवलोकनं, पाठनं, पठनं कथं करणीयम् इति। तदनन्तरे पाठ्यक्रमस्य निर्माणस्य सिद्धान्तः भवन्ति, पाठ्यक्रमस्य निर्माणस्य सिद्धान्तः तेषां पाठ्यक्रमे सम्यक् रूपेण क्रियते चेत्, पाठ्यक्रमस्य निर्माणं यदि क्रियते चेत् तदा तेषाम् आवश्यकता अस्माकं कृते भवति। कथं सामान्य पाठ्यक्रमस्य निर्माणं कथं भवेत् सर्वेषां कृते, यतोहि
कक्षायां छात्राणां स्तरं अनेकानेक भवति सामान्य छात्राः प्रखरबुद्धि छात्राः मंद छात्राः विशिष्ट छात्राः मंद हृदय इति छात्राः अतः सर्वेषां कृते पाठ्यक्रमस्य निर्माणं सामंजस्यपूर्वकेण कथं कार्यते इति चिंतनस्य कृते तेषां आवश्यकता अस्माकं कृते शिक्षाशास्त्रे पाठ्यक्रमे भवति। तृतीयं भवति पाठ योजना विविध प्रकार, पाठ योजना के विविध प्रकार अर्थात साहित्य से लेखन से विधा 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 भवन्ति तेषु गद्य विधा पद्य विधा कथा विधा इति अर्थात गद्य शिक्षण कथम कार्यते पद्य शिक्षण कथम भवेत् कथा शिक्षण कथम भवेत् कानि तस्य सोपानानि भवेत् इति सम्यक् रूपेण अनंतर कक्षायां पठिष्यामः तथा अग्रे दृश्य श्रव्य उपकरणानां महत्त्वं सर्वेषां शिक्षणस्य कृते दृश्य श्रव्य उपकरणानां महत्त्वं भवति परञ्च संस्कृत शिक्षणे तेषां दृश्य श्रव्य उपकरणानां कथं महत्त्वं भवेत् इति पाठनम् इति चिन्तनम् अग्रिम कक्षायां क्रमशः करिष्यामः तथा पंचमा अनुविधि अस्ति पाठ्य सहयोगी क्रियानां अवदानं योगदानं संस्कृत शिक्षणे अन्य शिक्षणेषु भी पाठ्य सहयोगी क्रियानां योगदानं अवदानं भवति परञ्च संस्कृत शिक्षणे पाठ्यक्रम पाठ्य सहयोगी क्रियानां अवदानं कथं भजति इति विषयम् अधिकृत्य पंचमा अनुविधि अग्रिम कक्षायां क्रमशः पठिष्यामः। अस्तु संस्कृत शिक्षण भवान् सर्वे शास्त्री कक्षाया छात्राः सन्ति नानाविधे तत्र विषयाः प्रचलन्ति यथा साहित्यं व्याकरणं ज्योतिषं वा योगम् इति तथा तत्र संस्कृत साहित्यस्य समावेशः अपि वैदिक वाङ्मयस्य समावेशः अपि तत्र भवेत् तत्र सर्वेषाम् अधिकृत्य संस्कृतं शिक्षणम् इति संस्कृत शिक्षणं कथं कार्यते संस्कृतस्य ज्ञानम् अपूर्वमस्ति अपारमस्ति अपरिमितमस्ति तत्र सर्वेषां शिक्षणम् इति कथं कार्यते कथं केन विधिना पाठ्यते पाठितुं शक्यते इति शिक्षाशास्त्रीय छात्राणाम् अपेक्षा अस्ति अतः शिक्षाशास्त्रीय छात्राणां कृते संस्कृतं कथं पाठनीयं वर्तते इति आवश्यकमस्ति ज्ञानम् आवश्यकमस्ति अतः बीएड माध्यमेन प्रशिक्षणमाध्यमेन शिक्षाशास्त्री प्रथम वर्षीय पाठ्यक्रम माध्यमेन इति ज्ञातुं शक्नुवन्तः सर्वे शिक्षाशास्त्री शास्त्रीय छात्राः कथं संस्कृतं पाठ्यते संस्कृतस्य शिक्षणं कथं कक्षायां भवेत् छात्राणां कृते सौविध्यं भवेत् सरलं भवेत् इति प्रयासः भवतां सर्वेषां कृते आवश्यकम् अस्ति यतो हि छात्राः विविधस्तरेषु अनेकानेक कक्षायां पठिष्यन्ति पठन्ति छात्राः तथा यदा प्राथमिक स्तरे संस्कृतस्य अध्ययनं प्राथमिक स्तरे कार्यते चेत् तदा कथं कार्ये कथं भवेत् छात्राणां कृते अध्यापकानां कृते कथं सरलं भवेत् कथं सौविध्यं भवेत् पठनस्य पाठनस्य च इति एतेषां सर्वेषां प्रयोगेण शिक्षणविधानां प्रयोगेण शिक्षणपद्धतीनां प्रयोगेण संस्कृतस्य शिक्षणं सरलं कार्यते भवेत् इति चिन्तनं कथं कार्यते कथं भवेत् इति प्रयासं सर्वे मिलित्वा अहम् अग्रिम कक्षायां करिष्यामि। अस्तु शोभनम् अनेकानेकानि संस्कृत उत्तर
करणानि पद्धतय सन्ति तेषां प्रयोगेन अहम् वा सर्वे मिलित्वा वयं करवामः। अस्तु शोभनं सुमंगलम्। नमो नमः सर्वेभ्यो। संस्कृत शिक्षा शास्त्री कक्षायां मोर मोर स्वागतं व्याहरामि। अधुना शिक्षा शास्त्रीय प्रथम वर्षस्य संस्कृत शिक्षणं प्रचलति। तत्र पाठ्यक्रमस्य परिचयाय इयं कक्षा अस्ति। अस्मिन् कक्षायां संस्कृत शिक्षणस्य पाठ्यक्रमस्य निर्धारणं विश्वविद्यालयेन कृतम् अस्ति। स कथम् अस्ति पाठ्यक्रमं प्रथमान्विति मध्ये के बिन्दवा पठनीया वर्तते तेषाम् अवलोकनं सम्यक्तया श्यामपट्टौ उपरि कर्तुं शक्यते। तेषां विवेचनं मया अत्र क्रियते कार्यते च। प्रथमान्विति मध्ये संस्कृत भाषाया प्रकृति इयं बिन्दवा सन्ति तेषां अवलोकनं विवेचनं कक्षायां भविष्यति अग्रिम कक्षायां। अधुना संस्कृत भाषाया प्रकृतिः इति विषयम् अधिकृत्य पाठ्यक्रमस्य परिचय रूपेण पठिष्यामः। संस्कृत भाषाया प्रकृति अर्थात् प्रकृति प्रत्ययानाम् उल्लेखेन संस्कृत शब्दस्य निर्माणं व्युत्पत्ति इति आधारीकृत्य वयं पठिष्यामः कक्षायां। तदनन्तरे संस्कृत भाषा या महत्वं नानाविध रूपे संस्कृत भाषा अस्माकं जीवने महत्वं आधत्ते कथम आधत्ते वैज्ञानिक रूपेण ऐतिहासिक रूपेण सांस्कृतिक रूपेण राष्ट्रीय रूपेण वैज्ञानिकं आध्यात्मिकं महत्वं अस्माकं जीवने भजति संस्कृत भाषा कथं वसति कियती वसति इति अग्रिम कक्षायां क्रमशः पठिष्यामः। यथा संस्कृति संस्कृताश्रितः संस्कृति संस्कृताश्रिता अधुना भारतीय संस्कृति अस्ति सा संस्कृत भाषाया एव आश्रिता अस्ति इति मत्वा भाषाया संस्कृत भाषाया अस्माकं दैनिक जीवने नित प्रति अस्ति कथम अस्ति कियति अस्ति एतेषाम् अवलोकनं संस्कृत साहित्यस्य अध्ययनेन कर्तुं शक्यते। तदनन्तरे आधुनिक भारते संस्कृत अध्यापनस्य आवश्यकता महत्वं च विश्वविद्यालयेन कल्पना कृतम् अस्ति यत् आधुनिक भारते अथवा आधुनिक भारतस्य नवनिर्माणं भवेत् चेत् तर्हि संस्कृतस्य अध्यापनं समाजस्य कृते कति आवश्यकता वर्तते कियती आवश्यकता वर्तते संस्कृतस्य अध्यापनस्य अध्यापकस्य वा महत्वं संस्कृतभाषाया समाजं प्रति कियती महत्वं भजति संस्कृतभाषा इति आधुनिकभारतस्य नवनिर्माणे इति संस्कृतविश्वविद्यालयेन निर्धारितं क्रियते अयं पाठ्यक्रमम्। अग्रिम बिन्दवः अस्ति पाठ्यचर्यायां संस्कृतस्य स्थानं प्रभावश्च। पाठ्यचर्यायां पाठ्यक्रमे संस्कृत भाषायाः स्थानं संस्कृतस्य स्थानं प्रभावश्च कथम् अस्ति संस्कृतभाषा पाठ्यक्रमे स्थानं भजति न वा कथं विद्यालयेषु पाठ्यते संस्कृतं प्राथमिकस्तरे पाठ्यते न वा माध्यमिक स्तरे पाठ्यते न वा उच्च माध्यमिक स्तरे संस्कृतस्य अध्ययन अध्यापनं भवति न वा इति संस्कृतस्य स्थानं प्रभावस्य विषये चिन्तयामः अग्रिम कक्षायाम्। अधुना यदि चिन्तनं कार्यते चेत् तदा पाठ्यचर्यायां संस्कृतस्य स्थानं कथम् अस्ति अस्माकं राजस्थाने राजस्थान सर्वकारेण पाठ्यक्रमे उच्च माध्यमिक स्तरे माध्यमिक स्तरे प्राथमिक स्तरे उच्च प्राथमिक स्तरे
नाना भाषा निर्धारिता सन्ति प्रथमा तो बालकस्य कृते प्राथमिक स्तरे उच्च प्राथमिक स्तरे मातृभाषा वा कापि मातृभाषा स्थानीय भाषा राज्यभाषा वा अयमेव अन्य अन्य रूपेण स्वीकृताः सन्ति तेषु उच्च प्राथमिक स्तरे त्रय भाषा स्वीकृत्य अध्ययन अध्यापन प्रचलति पाठ्यक्रम प्रचलति विद्यालयेषु पाठ्यते प्रथम भाषा रूपेण द्वितीय भाषा रूपेण तृतीय भाषा रूपेण अधुना राजस्थाने सर्वत्र यदा किदा यदि चिन्तयामः दर्शयामः तदा ज्ञातुं शक्यते तृतीय भाषा रूपेण थर्ड लैंग्वेज इति त्रिभाषा सूत्र सर्वकारेण राष्ट्रीय शिक्षा नीतौ निर्धारितम् अस्ति तत्र थर्ड लैंग्वेज सिस्टम तत्र त्रिभाषा सूत्र से निर्धारण प्रथम भाषा द्वितीय भाषा तृतीय भाषा रूपेण अध्ययन अध्यापन भाषाया अध्ययन प्रचलति प्राथमिक उच्च प्राथमिक स्तरे त्रय भाषा स्वीकृता सन्ति तेषु राजस्थाने तृतीय भाषा रूपेण महद स्थानं भजति संस्कृतम् विविध पाठ्यक्रमेषु संस्कृतस्य स्थानं पाठ्यक्रमाः सन्ति तत्र आधुनिक और परंपरागत धारायां अस्माकं शिक्षण पद्धतया संस्कृतस्य शिक्षणं परंपरागत धारायां भवति आधुनिक धारायां आंगल इति विद्यालया सामान्य विद्यालया ये सन्ति तेषां प्रचलनं भवति पूर्व प्राथमिक कक्षातः यत्र संस्कृतस्य अध्ययन अध्यापनं प्रचलति स भवति परंपरागत धारा येन स्वीकृत्य शास्त्री आचार्य इति कक्षा उपाधि धार्यते प्राप्यते च छात्रः सा भवति परंपरागत धारा आधुनिक धारा यत्र सर्वेषां विषयाणां समवायेन अध्ययन अध्यापनं प्रचलति स भवति आधुनिक धारा तत्र संस्कृतस्य स्थानमपि भवति तत्र संस्कृतस्य स्थानमपि भवति वैकल्पिक विषय रूपेण अनिवार्य विषय रूपेण यत्र प्रचलति स भवति परंपरागत धारा अग्रे एवमेव संस्कृतस्य स्थानम् अर्थात् परंपरागत धारायां मुख्य विषयत्वेन आधुनिक धारायां वैकल्पिक विषयत्वेन तत्र स्वीकृत्य अध्ययन अध्यापनं प्रचलति अतः विविध पाठ्यक्रमेषु संस्कृतस्य स्थानं कियति भवेत् कथं भवेत् आवश्यकम् अस्ति न वा इति चिन्तनम् अत्र कार्यते तदनन्तरे संस्कृतशिक्षणस्य समस्या समाजे संस्कृतशिक्षणम् अधिकृत्य ये पाठयन्ति जनाः अध्यापकाः आचार्यगणाः तेषां कृते का समस्या आयाति समाजे दरीदृश्यते अस्माकं मध्ये समाजस्य प्रति छात्राणां प्रति शिक्षकस्य प्रति समस्यानां समवायेन उल्लेख कृत्वा अत्र चिन्तनं करवामः यदि तेषाम् अपाकरणं कथं कर्तुं शक्यते तेषां निमज्जनं कथं कर्तुं शक्यते तदनन्तरे अध्यापकस्य गुणा बहवः सन्ति तत्र संस्कृत अध्यापकस्य गुणा कथं भवेत् संस्कृत अध्यापक कीदृशी भवेत् तस्य व्यक्तित्वं कथं भवेत् तस्य उत्तरदायित्वं च समाजस्य प्रति का स्यात् इति चिन्तयामः वय अत्र पठिताहार जनाः सन्ति ते सर्वे संस्कृतस्य शिक्षकाः अस्ति अतः सर्वेषां कृते अयं बिन्दु आवश्यकः वर्तते संस्कृतस्य अध्यापकस्य गुणा उत्तरदायित्वं च समाजस्य प्रति छात्राणां कृते संस्कृतसाहित्यं प्रति वा संस्कृतस्य विकासस्य प्रति वा उत्तरदायित्वं का स्यात् अग्रे संस्कृतशिक्षणस्य उद्देश्यानि कानि कानि सन्ति विविधस्तरेषु विद्यालयस्य विविधाः स्तराः प्रचलन्ति सर्वकारेण तत्र प्राथमिकस्तरम् अपि प्रचलति
अधुना तु पूर्व प्राथमिक स्तरम अपि प्रचलति माध्यम स्तरम उच्च माध्यमिक स्तरेषु वैशिष्ट्यानि तत्र संस्कृतस्य शिक्षणस्य उद्देश्यानि वैशिष्ट्यानि तत् संस्कृतं कथं पाठनीयं किमर्थं पाठनीयं वर्तते तेषां उद्देश्यानां निर्धारणं सम्यक्तया सर्वकारेण कृतम् अस्ति शिक्षण नीतौ तत्र कथं प्राप्यते तेषां तेषां आरोहणं कथं कर्तुं शक्यते छात्राः इति चिन्तनम् अग्रिम कक्षायां भविष्यति इति यदि वयं क्रमशः पठिष्यामः तदा सर्वेषां कृते सौविध्यं भविष्यति चेत् शिक्षाशास्त्रीय संस्कृत शिक्षणस्य पाठ्यक्रमे अध्ययनस्य अध्यापनस्य अधुना विद्याविधि रूपे छात्राणां कृते विश्वविद्यालयेन ये बिन्दवः निर्धारिताः सन्ति तेषां विवेचनं श्यामपट्टे लिखित्वा करिष्यामि अन्वितिविद्या वर्तते भाषायाः कौशलानि शिक्षण सूत्राणि सिद्धान्तः शिक्षण पद्धतयः अत्र प्रथम बिंदु अस्ति कौशलानां प्रकारः द्वितीयान्विति अस्ति विविध शिक्षणसूत्राणि बिंदु अस्ति संस्कृत शिक्षणस्य सामान्य सामान्यः सिद्धान्तः अग्रिम बिंदु अस्ति संस्कृत शिक्षणस्य पद्धतयः पाठशाला पद्धति इत्यादयः प्रथम द्वितीयान्विति रूपे स्वीकृत्वा विश्वविद्यालयेन निर्धारितं वर्तते भाषाया कौशलानि शिक्षणसूत्राणि सिद्धान्ता शिक्षणपद्धतयस्य अर्थात् भाषाया कौशलानि के भवन्ति कानि कानि भवन्ति कौशलानि इत्येषां विवेचनम् शिक्षण सूत्राणि कानि कानि के अस्ति शिक्षण सूत्रा तत्र
सिद्धांता शिक्षण पद्धतयः च अर्थात कौशलानां प्रकारः श्रवणं वाचनं लेखनं पठनं एतेषां चतुर्षु कौशलेषु विकासः कथं कार्यते शिक्षा शास्त्रीय छात्र छात्राणां कृते तथा च विद्यालय स्तरेषु छात्रेषु कथं कार्यते कमपि भाषा शिक्षणाय कमपि भाषा अध्ययनाय पठनाय पाठनाय च एतेषां चतुर्षु कौशलेषु विकासः यदि भवेत् छात्राणां कृते तदा भाषाया दक्षता प्राप्यते अतः अस्माकम् आवश्यकता वर्तते अस्माकी आवश्यकता अस्ति चतुर्षु कौशलेषु विकासः भवेत् कथं कार्यते कथं क्रियते चेत् एतेषां संयोजनं छात्राणां कृते शिक्षकस्य आवश्यकता अस्ति विविध शिक्षणसूत्राणि निर्धारिता सन्ति तत्र विविध शिक्षणसूत्राणि तेषु केचित् शिक्षणसूत्रा तत्र निर्धारिता क्रियते यथा सरलात् कठिनं प्रति सामान्य से ज्ञातात् अज्ञातं प्रति स्थूलात् सूक्ष्मं प्रति गुणात् अर्थं प्रति विशेषात् सामान्यं प्रति अनुभवात् तर्कं प्रति अनिश्चितात् निश्चितं प्रति मनोवैज्ञानिकात् तर्कं प्रति इति आगमनात् निगमनं प्रति एतानि शिक्षणसूत्राणि स्वीकृत्य यदि अध्यापकः पाठ्यते कक्षायां तदा छात्राणां कृते शिक्षणस्य कृते छात्राणां कृते ज्ञानस्य कृते ज्ञानार्जनाय कृते सरलं भवेत् शिक्षणं सौविध्यं भवेत् सरलता भवेत् इति संस्कृतशिक्षणस्य सामान्य सिद्धान्तः अपि पाठ्यक्रमस्य निर्माणाय संस्कृत अध्ययनस्य निर्माणाय संस्कृत पाठनस्य निर्माणाय संस्कृत शिक्षणस्य केचित् सामान्य सिद्धान्ताः सन्ति किमपि पाठ्यक्रमस्य सामान्य सिद्धान्ता भवितुं शक्यते परञ्च अत्र कक्षा संस्कृत शिक्षणस्य प्रचलति अतः संस्कृत शिक्षणस्य सामान्य सिद्धान्ता केचित् निर्धारिताः सन्ति विश्वविद्यालयेन तेषां एक अस्ति स्वाभाविकताया सिद्धांत द्वितीय अस्ति नमनीयताया सिद्धांत सक्रियताया सिद्धांत मौखिक कार्यकरणस्य सिद्धांत अनुपात क्रमश सिद्धांत बहुमुखी स्वतंत्रताया सिद्धांत व्यक्ति की भिन्नताया सिद्धांतानि तानि तेषां समवायेन एकस्य पाठ्यक्रमस्य निर्माणं भवेत् चेत् तर्हि अस्माकं कृते सौविध्यं भवेत् सरलं भवेत् तथा च छात्राणां कृते सापेक्षं भवेत् भवितुं शक्यते तदनन्तरे शिक्षणपद्धतयः यानि कानि केचित् बहूनि शिक्षणस्य पद्धतयः सन्ति तेषां केवलं समवायेन मेलनेन संयोजनेन यदि शिक्षणं क्रियते तदा सरलं भवेत् ज्ञानार्जने सहायकः भवेत् पाठशाला पद्धति तेषु एका अस्ति तत्र नेकानेकानि पद्धतयः सन्ति यथा व्याख्याविधि आगमनविधि निगमनविधि पुस्तकविधि एतानि तेषां प्रयोगः यदि शिक्षणे क्रियते शिक्षकः अध्यापकः भावी शिक्षकः तेषां कृते पठनस्य पाठनस्य सौविध्यं भवेत् एवमेव भण्डारकपद्धति प्रत्यक्षविधि सम्भाषणपद्धति समन्वयपद्धति एतेषामपि संयोजनं विश्वविद्यालयेन अत्र दातुमस्ति तेषां क्रमशः पठनं पाठनम् अनन्तरकक्षायां भवेत् एवमेव छात्राणां कृते विश्वविद्यालयेन प्रशिक्षण वर्गस्य कृते शिक्षा शास्त्रीय कक्षायां संस्कृत शिक्षणस्य पाठ्यक्रमस्य निर्धारणं कृतमस्ति अग्रिम तृतीयान्विति रूपेण चतुर्थ अनुमिति रूपेण पञ्चम अनुमिति रूपेण क्रमशः अग्रिम कक्षायां पठिष्यामः परञ्च सर्वेषां कृते
साधुवादं बहु धन्यवादं व्याहरामि यत्र शिक्षकः सन्ति शिक्षकस्य निर्माणस्य कृते अयं कक्षा प्रशिक्षणवर्गस्य कृते निर्धारितमस्ति अस्ति तेषां कृते कक्षायां गत्वा कथं पाठनीयं कथं वक्तव्यं चेत् तेषां सर्व अवलोकनेन अत्र ज्ञातुं शक्यते कथं संस्कृतस्य शिक्षणस्य अस्माकं कृते आवश्यकता वर्तते कथं पाठनस्य प्रकाराः सन्ति पाठ्ययोजनाया प्रकाराः कथं सन्ति केषां मेलनेन कथं पाठयितुं शक्यते अन्यत्र कक्षायां गत्वा विविधक्षेत्रेषु छात्राः शिक्षाशास्त्रीय अस्तु शोभनम् अग्रिमकक्षायां मिलिष्यामः।